ओम नमो भगवते वासुदेवाय। श्रीमद्वाल्मीकिरामायणम् आरण्यकाण्डम् एकादशः सर्गः। अगस्त्याश्रमः। अग्रतप्रययौ रामः सीता मध्ये सुमध्यमा। पृष्ठतस्तु धनुष्पाणिः लक्ष्मणोऽनुजगामः। तौ पश्यमानौ विविधान् शैलप्रस्थान् वनानि च नदी च विविधा रम्याः जग्मतु सीतया सह। सारसां चक्रवाकां च नदीपुलिनचारिणः सरांसि च सबद्मानि युक्तानि जलजैकगैः। यूतबद्धां च पृषदान् मदोन्मत्तान् विषानिनः महिषां च वराहां च नागां च द्रुमवैरिणः। ते गद्वा दूरमध्वानं लम्बमाने दिवाकरे ददृशु सहिता रम्यं तटाकं योजनायतं पद्मपुष्करसम्बादं गजयूतैरलङ्कृतं सारसैर्हंसकादम्बैः सङ्कुलं जलचारिभिः। प्रसन्नसलिले रम्ये तस्मिन् सरसि शुश्रुवे गीतवादिद्रनिर्घोषः न तु कश्चन दृश्यते। ततः कौतूहलाद्रामः लक्ष्मणश्च महाबलः मुनिं धर्मभृतं नाम प्रष्टुं समुपचक्रमे। इदमद्यद्भुतं श्रुत्वा सर्वेषां नो महामुने कौतूहलं महज्जातं किमिदं साधु कथ्यतां। वक्तव्यं यदि चेद्विप्र नादिगुह्यमपि प्रभो। तेनैव मुक्तो धर्मात्मा राघवेन मुनिस्तथा। प्रभावं सरसकृष्णम् आख्यातुम् उपचक्रमे। इदं पञ्चाप्सरो नाम तटाकं सार्वकालिकं निर्मितं तपसा राम मुनिना माण्डकर्णिना। सहितेऽपि तपस्तीव्रं माण्डकर्णिर्महामुनिः 10 वर्षसहस्राणि वायुभक्षो जलाश्रयः। ततः प्रव्यथिता सर्वे देवासाग्निपुरोगमाः अब्रुवन् वचनं सर्वे परस्परसमागताः। अस्माकं कस्यचित्स्थानम् एष प्रार्थयते मुनिः इति संविघ्नमनसः सर्वे ते त्रिदिवौकसः। तत्र कर्तुं तपोविघ्नं देवैः सर्वैर्नियोजिताः। प्रधानाप्सरसः 5 विद्युच्चलितवर्चसः अप्सरोभिस्ततस्ताभिः मुनिर्दृष्टः परावरः। नीतो मदनवश्यत्वं सुराणां कार्यसिद्धये। ताश्चैवाप्सरसः 5 मुने पत्नीत्वमागताः। तटाके निर्मितं तासाम् अस्मिन्नन्तर्हितं गृहं। तथैवाप्सरसः 5 निवसन्त्यो यथा सुखं रमयन्ति तपोयोगाद् मुनिं यौवनमास्थितं। तासां सङ्क्रीडमानानाम् एष वादित्रनिस्वनः। श्रूयते भूषणोन्मिश्रः गीतशब्दो मनोहरः। आश्चर्यमिति तस्यैतद् वचनं भावितात्मनः। राघव प्रतिजग्राह सह भ्रात्रा महायशाः। एवं कथयमानस्य ददर्शाश्रममण्डलं कुशचीरपरिक्षिप्तं ब्राह्म्या लक्ष्म्या समावृतं। प्रविश्य सह वैदेह्या लक्ष्मणेन च राघवः उवास मुनिभिः सर्वैः पूज्यमानो महायशाः। तथा तस्मिन् स काकुत्स्थः
श्रीमद्याश्रममण्डले उषित्वा तु सुखं तत्र पूज्यमानो महर्षिभिः जगाम चाश्रमांस्तेषां पर्यायेण तपस्विनां येषामुषितवान् पूर्वं सकाशे स महास्त्रविन् क्वचित् परिदशान्मासान् एकं संवत्सरं क्वचिच्च चतुरो मासान् पञ्चषट्चापरान् क्वचिन् अपरत्राधिकं मासाद् अप्यर्धमधिकं क्वचिन् त्रीन्मासानष्टमासां च राघवो न्यवसत्सुखम् एवं संवसतस्तस्य मुनीनामाश्रमेषु वै रमतच्चानुकूल्येन ययुसंवत्सरादश परिवृत्य च धर्मज्ञः राघवः सह सीतया सुधिष्णस्याश्रमं श्रीमान् पुनरेवाजगामः स तमाश्रममासाद्य मुनिभिः प्रतिपूजितः तत्रापि न्यवसद्रामः किञ्चित् कालमरिन्दमः अथाश्रमस्थो विनयात् कदाचित्तं महामुनिम् उपासीन च काकुत्स्थः सुधिष्णम् इदमब्रवीत् अस्मिन्नरण्ये भगवन् अगस्त्यो मुनिसत्तमः वसतीति मया नित्यं कथा कथयतां श्रुतं न तु जानामि तं देशं वनस्यास्य महत्तया कुत्राश्रममिदं पुण्यं महर्षेस्तस्य धीमतः प्रसादात् तत्र भवतः सानुजः सह सीतयाम् अगस्त्यम् अभिगच्छेयम् अभिवादयितुं मुनिं मनोरथो महानेशः हृदि मे परिवर्तते यदहं तं मुनिवरं शुश्रूषेयमपि स्वयम् इति रामस्य स मुनिः श्रुत्वा धर्मात्मनो वचः सुधिष्णप्रत्युवाचेदं प्रीतो दशरथात्मजम् अहमप्येतदेव त्वां वक्तुकामस लक्ष्मणम् अगस्त्यम् अभिगच्छेति सीतया सह राघव दिष्ट्या द्विदानीमर्तेऽस्मिन् स्वयमेव ब्रवीषि माम् अहमाख्यामि ते वक्ष यद्रागस्त्यो महामुनिः योजनान्याश्रमात्स्मात् तदा चत्वारि वै ततः दक्षिणेन महां श्रीन्मान् अगस्त्यभ्रातुराश्रमः स्थलीप्राये वनोद्देशे पिप्पलीवनशोभिते बहुपुष्पफले रम्ये नानाशकुनिनादिते पद्मिन्यो विविधास्तत्र प्रसन्नसलिला शिवाः हंसकारण्डवाकीर्णाः चक्रवाकोपशोभिताः तत्रैकां रजनीं व्युष्य प्रभाते रामगम्यतां दक्षिणां दिशमास्ताय वनषण्डस्य पार्श्वतः तत्रागस्त्याश्रमपदं गत्वा योजनमन्तरं रमणीये वनोद्देशे बहुपादपसंवृते रंस्यते तत्र वैदेही लक्ष्मणश्च सह त्वया सखि रम्यो वनोद्देशः बहुपादपसङ्कुलः यदि बुद्धिकृता द्रष्टुम् अगस्त्यं तं महामुनिम् अद्यैव गमने बुद्धिं रोचयस्य महायशः इति रामो मुने श्रुत्वा सह भ्रात्राभिवाद्य च प्रतस्ते अगस्त्यमुद्दिश्य सानुजः सीतया सह पश्यन् वनानि रम्यानि पर्वतां चाप्रसन्निभान् सरांसि सरिदश्चैव पदिमार्गवशानुगाः सुधिष्णेनोपदिष्टेन गत्वा तेन पता सुखम् इदं परमसंहृष्टः वाक्यं लक्ष्मणमब्रवीत् एतदेवाश्रमपदं नूनं तस्य महात्मनः अगस्त्यस्य मुनेर्भ्रातुः दृश्यते पुण्यकर्मणः
यथा हि मे वनस्यास्य ज्ञातापतिसहस्रशः सन्नताफलभारेण पुष्पभारेण च द्रुमाः पिप्पलीनां च पक्वानां वना तस्मादुपागतः गन्धोऽयं पवनोक्षिप्तः सहसा कटुकोदयः तत्र तत्र च दृश्यन्ते संक्षिप्ता काष्ठसञ्चयाः लूना च पदि दृश्यन्ते दर्भा वैडूर्यवर्चसः एतच्च वनमध्यस्थं कृष्णाभ्रशिखरोपमम् पावकस्पाश्रमस्तस्य धूमाग्रं सम्प्रदृश्यते विविक्तेषु च तीर्थेषु कृतस्नानाद्विजातयः पुष्पोपहारं कुर्वन्ति कुसुमैः स्वयमार्जितैः तत्सुतीक्ष्णस्य वचनं यथा सौम्यमया श्रुतम् अगस्त्यस्याश्रमो भ्रातुः नूनमेष भविष्यति निगृह्य तरसा मृत्युं लोकानां हितकाम्यया यस्य भ्रात्रा कृतेयं दिक् शरण्या पुण्यकर्मणाम् इहैकथाखिल क्रूरः वातापिरपि चेल्वलः भ्रातरौ सहिता वास्तां ब्राह्मणग्नौ महासुरौ धारयन् ब्राह्मणं रूपम् इल्वलः संस्कृतं वदन् आमन्त्रयति विप्रान् स्म श्राद्धमुद्दिश्य निर्गृणः भ्रातरं संस्कृतं कृत्वा ततस्तं मेषरूपिणं तान् द्विजान् भोजयामास श्राद्धदृष्टेन कर्मणा ततो भुक्तवतां तेषां विप्राणामिल्वलो ब्रवीत् वातापे निष्क्रमस्वेति स्वरेण मकथा वदन् ततो भ्रातुर्वच श्रुत्वा वातापिर्मेषवन्नदन् भिद्वा शरीराणि ब्राह्मणानां विनिष्पतन् ब्राह्मणानां सहस्राणि तैरेवं कामरूपिभिः विनाशितानि संहत्य निद्यशपिशिताशनैः अगस्त्येन तदा देवैः प्रार्थितेन महर्षिणाम् अनुभूय किल श्राद्धे भक्षितः स महासुरः ततः सम्पन्नमित्युक्त्वा दद्वा हस्तोदकं ततः भ्रातरं निष्क्रमस्वेति चेल्वलः सोऽभ्यभाषत सतं तथा भाषमानं भ्रातरं विप्रगादिनम् अब्रवीत् प्रहसन् धीमान् अगस्त्यो मुनिसत्तमः कुतो निष्क्रमितुं शक्तिः मया जीर्णस्य रक्षसः भ्रातुस्ते मेषरूपस्य गदस्य यमसाधनम् अध तस्य वच श्रुत्वा भ्रातुर्निधनसंश्रयं प्रदर्शयितुमारेभे मुनिं क्रोधान्निशाचरः सोऽभिद्रवन्मुनिश्रेष्ठं मुनिना दीप्ततेजसा चक्षुषा नलकल्पेन निर्दग्धो निधनं गतः तस्यायमाश्रमो भ्रातुः तटाकवनशोभितः विप्रानुकम्पयायेन कर्मेदं दुष्करं कृतम् एवं कथयमानस्य तस्य सौमित्रिणा सह रामस्यास्तं गतः सूर्यः सन्ध्याकालोऽभ्यवर्तत उपास्य पश्चिमां सन्ध्यां सह भ्रात्रा यथाविधि प्रविवेशाश्रमपदं तं ऋषिं शोभ्यवादयन् सम्यक् प्रतिगृहीतश्च मुनिना तेन राघवः न्यवसत्तां निशामेकां प्राश्यमूलफलानि च तस्यां रात्यां व्यतीतायां विमले सूर्यमण्डले भ्रातरं तमकस्त्यस्य ह्यामन्त्रयत राघवः अभिवादये त्वां भगवन् सुगमद्युषितो निशाम् आमन्त्रये त्वां गच्छामि गुरुं ते द्रष्टुमग्रजं गम्यतामिति तेनोक्तः जगाम रघुनन्दनः
यतोद्दिष्टेन मार्गेण वनं तच्चावलोकयन् नीवारान् पसनान् स्थालान् स्तिनिशान् वञ्जुलान् दवान् चिरिबिल्वान् मधुकां च बिल्वानपि च तिन्दुकान् पुष्पितान् पुष्पिताग्राभिः लताभिरनुवेष्टितान् ददर्श रामशदशक तत्र कान्तारपादपान् हस्तिहस्तैर्विमृदितान् वानरैरुपशोभितान् मत्तैः शकुनिशङ्कैश्च शदशप्रतिनादितान् ततोऽब्रवीत् समीपस्थं रामो राजीवलोचनः भृष्टतोऽनुगतं वीरं लक्ष्मणं लक्ष्मीवर्धनं स्निग्धपत्रा यदा वृक्षाः यथा शान्तमृगद्विजाः आश्रमो नातिदूरस्थः महर्षेर्भावितात्मनः अगस्त्य इति विख्यातः लोके स्वेनैव कर्मणा आश्रमो दृश्यते तस्य परिश्रान्तश्रमापगः प्राज्यधूमाकुलवनः चीरमाला परिष्कृतः प्रशान्तमृगयूतच्च नानाशकुनिनादितः निगृह्य तरसा मृत्युं लोकानां हितकाम्यया दक्षिणाधिकृतायेन शरण्या पुण्यकर्मणा तस्येदमाश्रमपदं प्रभावाद्यस्य राक्षसैः दिगियं दक्षिणात्रासान् दृश्यते नोपभुज्यते यदा प्रभृति चाक्रान्ता दिगियं पुण्यकर्मणा तदा प्रभृति निर्वैराः प्रशान्ता पिशिताशनाः नाम्ना चेयं भगवतः दक्षिणादिक्प्रदक्षिणा प्रतिता त्रिषु लोकेषु दुर्दर्शा क्रूरकर्मभिः गतिं निरोद्धुं निरतः भास्करस्याचलोत्तमः निदेशं पालयन् यस्य विन्ध्यशैलो न वर्धते अयं दीर्घायुषस्तस्य लोके विश्रुतकर्मणः अगस्त्यस्याश्रमः श्रीमान् विनीतजनसेवितः एष लोकार्चितः साधुः हिते नित्यरतः सताम् अस्मानभिगदानेशः श्रेयसा योजयिष्यति आराधयिष्यां यत्राहम् अगस्त्यं तं महामुनिं शेषं च वनवासस्य सौम्य वक्ष्याम्यहं प्रभो अत्र देवास गन्धर्वाः सिद्धा च परमर्षयः अगस्त्यं नियताहारं सततं पर्युपासते नात्र जीवेन्मृषावादी क्रूरो वा यदि वा षटः नृशंसकामवृत्तो वा मुनिरेष तथाविदः अत्र देवा च यक्षा च नागा च पदकैः सह वसन्ति नियताहाराः धर्ममाराधयिष्णवः अत्र सिद्धा महात्मानः विमानैः सूर्यसन्निभैः त्यक्तदेहानवैर्देहैः स्वर्यादा परमर्षयः यक्षत्वममरत्वं च राज्यानि विविधानि च अत्र देवा प्रयच्छन्ति भूतैराराधिता शुभैः आगदास्माश्रमपदं सौमित्रे प्रविशाग्रदः निवेदयेह मां प्राप्तं ऋषये सीतया सह। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायाम् आरण्यकाण्डे अगस्त्याश्रमो नाम 11 सर्गः। श्रीदाशरथाय विद्महे सीतावल्लभाय धीमहि तन्नो राम प्रचोदयात्। जानकीकान्तस्मरणं जय जय राम राम।